धाष्टोत्तरशतनामस्तोत्रम् ध्यानम् हेमाभां द्विभुजां वराभयकरां नीलां वरेणावृतां श्यामक्रोडविलासिनीं भगवतीं सिन्दूरपुञ्जोजनाम् लोलाक्षीं नवयौवनां स्मितमुखीं बिम्बाधरां राधिकाम् नित्यानन्दमयीं विलासनिलयां दिव्याङ्गभूषां भजे स्तोत्रं तथा समप्रवक्ष्यामि नाम्नाष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवं राधिकासुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी धर्वी वृषभानुजा वीणापाणी स्मृत मुखी गोवर्धन गोवर्धनचरी गोपी गोपीवेश मनोहरा चंद्रवली सपत्नी चर्पणा कलावती कृपावती सुप्रतीका तरुणी हृदयंगमा कृष्ण प्रिया कृष्ण सखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्याचारुविग्रहा केकराक्षी हरे कान्ता महालक्ष्मी सुकेलिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुताराधा किशोरी ललितालता विद्वद्वल्ली काञ्चनाभा मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणि वर्षिणि वीरा धीराधाराधराधृतिः यौवनस्था वनस्था च मधुरा मधुरा वृषभानुपुरा लीला विशारदा दानलीला दानदात्री दण्डहस्ता भ्रुवोन्नताधुरास्याम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवस्यत्वकारिणी तारिणी हारिणी लीला शीला लीला ललामिका गोपाली दधि विक्रे मुग्धा च मध्य का स्वाधीन पति का चोक्ता खंडिताया भीसारिका रिना रसशास्त्री रस पाल पालिका लालिका लज्जा लालसा च सुप्रसन्ना महामति मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नाष्टोत्तरं शतं कीर्तयेत्प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण एक वशीवती केशवह।